ह्रीं नमः शिव ब्रह्मज्ञानमृतमं प्रसाद्यसेमतसुरुचा व्यानावाहसबुद्धिनियपमासविष्टाचतसौजन्यमसदसोः इदं विष्णुरक्रमेतरधानजदेवतं समूढमस्य पाकं त्रयत्र्यम्बकमिजामहे सुगन्धिं विष्टवर्धनमर्वारकमिवन्धनान् मृत्योर्मुक्षेमामृतात् ह्रीं नमः अर्भितानरसिकां सहुक्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधां धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमं कुशधरां स्रग्भ्रूषितां ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीं कैलासे कमनीयरत्नखचिते कल्पद्रमूले स्थितं कर्पूरस्फटिकेन्दुसुन्दरतनं कात्यायनीसेवितं गङ्गोत्तुङ्गतरङ्गरञ्जितजटाभारं कृपासागरं कण्ठालङ्कृतशेषभूषणमम मृत्युञ्जयं भावयेत् हरिं कालासनगर्भितानरसिकां सहुक्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधां धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमं